नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतलललाक्षारसचणम् समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदा लोक्यासं काकुलितहृदयो हासजनकः स्वकुम्भो हेरम्बः परिमृशति हस्तेन झटिति अमोते वक्षोजौ अमृतरसमाणिक्यकुतुकौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधौ सङ्घरसिकौ कुमारावत्यापि द्विरदवदनक्रौञ्चदळनौ वहन्त्यम्बस्तम्भे रमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचा भोगो बिम्बाधररुचिभिरन्तः सबलितां प्रतापव्यामिश्रां पुरदमयतु कीर्तिमिवते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभिसरसीकृतसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावळिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे दृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तर्गतं तनुभूतं व्योमप्रविश दिवनाभिं कुहरणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावळिलता कलावालं कुण्डं कुसुमसरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारीतिलकसनकैस्तृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्तेभ्यो भवतु कुशलं शैलतनये कुचौ सद्यस्यत्यत्तटघटितकूर्पा सभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमितिवलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवली वल्लिभिरवा।